नमस्सर्वेभ्यः सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे ताळवाद्यविधिः नाम 31तम अध्यायं शृणुमः। वाद्यं तु यत्घनं प्रोक्तं कलापातलयान्वितं कालस्तस्य प्रमाणं हि विज्ञेयं ताळयोगतः। या लौकिकी कलाकाष्ठा निमेषाश्चात् स्मृता बुधैः न सा ताळकला ज्ञेया ह्यन्येषा ताळगा कला। 18 काष्ठात्रिंशत्तु ता कला निमेषाः पञ्चमात्रा स्यात् मात्रायोगात् कला स्मृता। निमेषा पञ्चविज्ञेया गीतकाले कलान्तरं ततः कलाकालकृतो लय इत्यभिसज्ञितः। त्रयो लयास्तु विज्ञेया द्रुतमध्यविलम्बिता। यत्र तु लयो मध्यस्तत्प्रमाणकला भवेत्। कलाकालप्रमाणेन ताळ इत्यभिसज्ञितः। त्रिविधा सा च विज्ञेया त्रिमार्गनियता बुधैः चित्रे द्विमात्रा कर्तव्या वृत्तौ सा द्विगुणा स्मृता। चतुर्गुणो दक्षिणे स्यात् इत्येवं त्रिविधं कला। चतुरश्रस्तथा त्र्यश्रस्ताळो द्विविध एव हि। द्विविधस्यापि ताळस्य त्वेका प्रकृतिरिष्यते। तथा योनिद्वयं चात्र कीर्त्यमानं निबोधत। चञ्चत्पुटश्च विज्ञेयस्तथा चाचपुटो बुधैः। चतुरश्रस्तु विज्ञेयस्ताळश्चञ्चत्पुटो बुधैः। त्रिश्रश्चापुपुटः प्रोक्ता गुरुलघ्वाक्षरान्वितः। आदौ गुर्वक्षरं ज्ञेयं लघूनि गुरु चैव हि। त्रिश्रस्स खलु विज्ञेयस्ताळश्चापपुटो बुधैः। आदौ द्वे गुरुनि यत्र लघु च प्लुतमेव च। स विज्ञेयः प्रयोगज्ञैस्ताळश्चञ्चत्पुटाश्रयः। सन्निपातस्तः शम्यातालशम्या तथैव च। एवमेककलः शुद्धो योज्यश्चञ्चत्पुटो बुधैः। शम्यातालौ द्विरभ्यस्तौ तालशम्या तथापि वा। सन्निपातादिको ज्ञेयः शम्यादिश्च तथा परः। तालादिश्च तथा भेदैरुत्युतश्चञ्चत्पुटो भवेत्। शम्यादिगस्तु विज्ञेयस्तज्ञैरासात् आसारितादिषु। तालादिगस्तथा प्रोक्तो विद्वद्भिः पाणिकादिषु। चञ्चत्पुटस्य ये भावाः सन्निपातादयश्च ये त एव भेदा विज्ञेया बुधैश्चापपुटे पृथक्। सन्निपातादिगस्त्वस्य बालवान्नेतरौ तथा। षट्कलो गोष्ठकलश्चैव ताळो ह्यस्मात् प्रवर्तते।
द्विप्रकारः पुनश्चायं निःशब्दः शब्दवांस्तथा अनयोर्मिश्रभावात् तु मिश्रस्तालः प्रकीर्तितः शम्यतालप्रवेशेन त्रिश्रोण्योऽभिविधीयते षट्पिता पुत्रगकृतः पञ्चपाणिरुदाहृतः आद्यं प्लुतं द्वितीयं च लघु यत्राक्षरं भवेत् तृतीयं च चतुर्थं च गुरुणी पञ्चमं लघु प्लुतान्तः षट्पिता पुत्रो गुरुलाघवसंयुतः पञ्चपाणिः सविज्ञेयः षट्पादस्तु षडक्षरः सन्निपातस्ततः तालः शम्यातालस्तथैव च शम्या चैव हि तालं च षट्पादास्तस्य कीर्तिताः तालादिस्त्रिश्रभेदोऽन्यः सम्बक्वेष्टागसज्ञितः गुरुपञ्चाक्षराद्यन्तप्लुतमात्रा समन्वितः त्रिश्रं सर्वगुरुं कृत्वा निष्क्रामं तत्र योजयेत् शम्याद्वयं ततस्त्वेष उद्घट्टः कथितो बुधैः व्युत्तस्य युग्ममोजश्च पञ्चताला भवन्ति हि मिश्रा गीताङ्गसंयुक्ता ज्ञेया ह्युत्कट्टगादयः कला पञ्च तथा सप्त पुनर्नव च कीर्तिताः दशैकादश चैवेते सङ्कीर्णाः समुदाहृताः न ह्येषामुपयोगोऽस्ति सप्तरूपे ध्रुवासु वा प्रवृत्तादिषु कर्तव्या एते भूयः प्रयोक्तृभिः यथाक्षरोऽध्यद्विकलस्तथा चैव चतुष्कलः त्रयो भेदा हि तालस्य द्विगुणा स्मृताः चतुरश्रस्त्रिभिर्भेदैस्तालस्तु परिकीर्तितः चतुष्कलो हृष्टकलः कला षोडशकः पुनः त्रिश्रस्तालस्तु षट्भेदस्त्रिकलः षट्कलस्तथा कला द्वादश चैव स्यात् चतुर्विंशतिरेव च तथाष्टौ च तथा षण्णवतिः कला तालो नवविधश्चायम् समासात् परिकीर्तितः तत्रावाबोधनिष्क्रामो विक्षेपोऽथ प्रवेशकः चतुर्विकल्प इत्येवं निःशब्दः परिकीर्तितः शम्यातालो ध्रुवश्चैव सन्निपातस्तथा परः इति शब्देन संयुक्तो विज्ञेयोऽपि चतुर्विधः एतेषामेष वक्ष्यामि हस्ताङ्गुलिविकल्पनम् उत्तानाङ्गुलिसङ्कोच आवाप इति संज्ञितः निष्क्रामोऽधोगतस्य स्यादङ्गुलीनां प्रसारणम्
तस्य दक्षिणतः क्षेपो विक्षेप इति संज्ञितः। निवर्तनं च हस्तस्य प्रवेशोऽधोमुखस्य तु यदा चतुष्कलो योगस्तदा द्वेषविधिः स्मृतः। निष्क्रामश्च प्रवेशश्च द्विकले परिकीर्तितौ येषामन्तरपातास्तु पादसंज्ञा प्रकीर्तिताः। शम्यातारस्तु विज्ञेयः सन्निपातस्तथैव च सप्यहस्तनिपातस्याच्छम्यातालस्तु वामतः हस्तयोस्तु समः पादः सन्निपात इति स्मृतः। कलाया त्रिविधं प्रोक्ता तस्या पादो ध्रुवस्मृतः। यथाक्षरस्य तालस्य स च गुर्वक्षरस्मृतः। यथाक्षरकृतैः पादैस्तालो ज्ञेयो यथाक्षरः गुर्वक्षरैश्च विश्लिष्टैः स एव द्विकलो भवेत्। दुर्भावाद्विकलस्यापि विज्ञेयोऽथ चतुष्कलः त्रिस्रश्च चतुरस्रश्च षट्कलोष्टकलः स्मृतः। ध्रुवाणां च भवेत्तालस्तं च वक्ष्यामि तत्त्वतः। कनिष्ठाङ्गुलिनिष्क्रामः शम्या चैव ततो भवेत्। कनिष्ठानामिकाभ्यां तु निष्क्रामोऽतो विधीयते। ततश्च तालः कर्तव्यः शम्या चैव तु पञ्चमी। प्रवेशो मध्यमा षष्ठः कर्तव्यस्तर्जनीकृतः। निष्क्रामः सन्निपातोऽन्ते नित्यमष्टकलो भवेत्। एष युग्मे कलापाद विकल्पोऽङ्गुलिभिः कृतः। कनिष्ठाङ्गुलिनिष्क्रामः प्रथमा तु कला भवेत्। शम्या पादो द्वितीया च तृतीया ताल एव च। शम्या तादश्चतुर्थी तु पञ्चमी तर्जनी क्रमात्। षष्ठश्च सन्निपातस्यादेश वै षट्कलो विधिः। एष त्रिस्रे कलापाद। कनिष्ठाङ्गुलिनिष्क्रामः प्रथमा तु कला भवेत्। शम्या पादो द्वितीया च तृतीया ताल एव च। शम्या तादश्चतुर्थी तु पञ्चमी तर्जनी क्रमात्। षष्ठश्च सन्निपातस्यादेश वै षट्कलो विधिः। एष त्रिस्रे कलापादविकल्पोऽङ्गुलिभिः कृतः। कनिष्ठाङ्गुलिनिष्क्रामः प्रवेशश्च ततो भवेत्। कनिष्ठानामिकास्थाने ततस्तालस्तृतीयकः। शम्यापादश्चतुर्थी तु निष्क्रामो मध्यमा कृतः। षष्ठस्तालस्ततो ज्ञेयो निष्क्रामस्तर्जनी कृतः। शम्याष्टमी ततस्तालो नवमी तु कला स्मृता। कनिष्ठिका प्रवेशस्तु दशमी तु कला भवेत्। निष्क्रामशैव तर्जन्या तदनन्तरमिष्यते। सन्निपातस्तथान्ते च कला द्वादशके भवेत्। एष त्वावापविक्षेप व्यवधानेन पण्डितैः
विधिश्च दुष्कुलो ज्ञेयः प्रागुक्ताङ्गुलिभिः कृतः द्विकलश्च दुष्कलश्च पादभागः प्रकीर्तितः चत्वारः पादभागास्तु मात्रेति परिचोद्यते चञ्चत्कुडस्य तालस्य तथा चापकुडस्य च पञ्चपाणिश्च विहिता भेदा ह्येते पृथक् पृथक् एवमेष मया तालः समासात् परिकीर्तितः आसारिते वर्धमाने गीताङ्गेषु च यत्स्मृतः अधासारितकानां तु सम्प्रवक्ष्यामि। लक्षणं छेदं चञ्चत्पुडस्यादौ कृत्वा लघुगुरुप्लुतैः पञ्चपाणिं ततः कुर्यात् द्विरभ्यस्तं प्रयोगवित् यथाक्षरं तु सर्वत्र यथावत् विनिवेशयेत् शम्यतालं पुनश्चैव शम्यातालमथापि च अद्येक्षरे सन्निपातं पञ्चपाणिश्च योजयेत् तालं शम्यां च तालश्च शम्यातालौ ततः परम् एष एव द्वितीयेऽपि पञ्चपाणौ विधिस्मृतः प्लुतच्छेदे तु तस्येष्टः सन्निपातः प्रयोक्तृभिः एवं यथाक्षरं ज्ञेयं कनिष्ठासारितं बुधैः यथाक्षरस्याक्षरैश्च तालपातान् निबोधता चकारे तु भवेत् शम्या द्वितीये ताल एव च पुकारे तु पुनः शम्यात् डकारे ताल एव च एवं चञ्चत्पुडो ज्ञेयः पञ्चपाणिरतः परम् षट्कारे सन्निपातस्यात् पिकारे ताल एव च ताकारे तु भवेत् शम्या पुकारे ताल एव च त्रकारे तु भवेत् शम्या ककारे ताल एव च द्वितीयोऽप्येवमेव स्यात्सन्निपातस्ततः परम् गुर्वक्षराणां विश्लेषादेवमेव तु मध्यमम् विश्लेषितानामीशां तु दुर्भावे या कला भवेत् पादान्ते सा प्रयोक्तव्या यथावदनुपूर्वशः दुर्भावान् मध्यमस्यैव ज्येष्ठमित्यभिधीयते मध्यमस्य विधानेन न्यसेच्छद्विगुणाः कलाः सन्निपातेर्निपातैश्च तेषां वस्तु प्रकीर्तितम् समासलक्षणं चैव गदतो मे निबोधत अष्टौ तालास्तु षट्शम्याः सन्निपातास्त्रयस्तथा आसारिते विधिर्ह्येष एकैकस्मिन् प्रकीर्तितः चत्वारस्तु गणायुग्मे त्रिश्रे षट्परिकीर्तिताः द्वितीयपञ्चपाणौ तु सार्धा षट्परिकीर्तिताः अन्ते च सन्निपातः स्यात् सर्वेषामप्ययं विधिः। इति भारतीये नाट्यशास्त्रे तालवाद्यविधिः नाम 31तम अध्यायस्य प्रथमभागः समाप्तः। धन्यवादः।